श्रीगुरुभ्यो नमः हरिः ॐ श्रीमध्वपद्मनाभार्यलक्ष्मीधरमुनीनहं सङ्कर्षणार्यं परशुरामाख्यं च गुरुं भजे आदिराजमुनीशानं सत्यव्रत इतीश्वरं स्वर्णवर्ण इतिं नौमि वन्दे श्रीपादलाड्गुरुं हयग्रीवगुरुं वन्दे नोमि श्रीपतितीर्थकम् श्रीधराख्यतिश्रेष्ठ गोपाल तथा रामचंद्र रामचंद्रमु निगुनाथ्योगिमं लक्षीमनोहृत लक्ष्मी लक्षीपतिगुम तथा लक्ष्मीनाथ मुनि लक्ष्मीकासुतीक्रीका श्री वंदे मुनीन्द्रम तथा श्री विद्या विद्याजान्याण निध्याख्योगिनम गुणसारनिधिं वन्दे श्रीमत्प्राज्ञनिधिं तथा श्रीमत्सुबोधवैराग्यसम्पन्नान् नौमि सद्गुरून् श्रीमत्सुज्ञानसुगुणसुधीमेधानिधींस्तथा दयासत्यनिधिन् वन्दे विजयाख्यनिधिं भजे श्रीविज्ञाननिधिं वन्दे श्रीकेशवनिधिं तथा आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विज्ञाः प्रणश्यन्ति सिद्ध्यञ्चितमनोरताः